ଜୟ ମା ଲକ୍ଷ୍ମୀ। ବନ୍ଧୁଗଣ, ମୋର ଏହି ଶ୍ରୀଜୀ ଭକ୍ତି ଚ୍ୟାନେଲକୁ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ। ଆଜି ଆମେ ଶ୍ରବଣ କରିବା ସର୍ବଦେବକୃତ ଲକ୍ଷ୍ମୀଙ୍କ ସ୍ତୋତ୍ର ଏବଂ ଲକ୍ଷ୍ମୀଙ୍କର ଅଷ୍ଟୋତ୍ତର ଶତନାମ। ଏହା ପାଠ କରିବା ଦ୍ୱାରା କିମ୍ବା ଶ୍ରବଣ କରିବା ଦ୍ୱାରା ମା ଲକ୍ଷ୍ମୀଙ୍କ କୃପାରୁ ଧନ, ସୁଖ, ସମୃଦ୍ଧି ଓ ସୌଭାଗ୍ୟ ପ୍ରାପ୍ତ ହୋଇଥାଏ। ଘରୁ ଆର୍ଥିକ ଅନାଟନ ଏବଂ ଦାରିଦ୍ର୍ୟ ଦୂର ହୋଇ ଧନ ବୈଭବ ପ୍ରାପ୍ତ ହୋଇଥାଏ। ଜୀବନରୁ ନକାରାତ୍ମକତା ଦୂର ହୋଇ ସକାରାତ୍ମକ ଶକ୍ତି ଏବଂ ମାନସିକ ଶାନ୍ତି ମିଳିଥାଏ। ଏହି ନାମାବଳୀର ଜପ ବା ପାଠ ଦ୍ୱାରା ସୌନ୍ଦର୍ଯ୍ୟ, ଯୌବନ ଏବଂ ଉଚ୍ଚ ସୁଖର ପ୍ରାପ୍ତି ହୋଇଥାଏ। ପ୍ରତ୍ୟେକ ଶୁକ୍ରବାର ଦିନ ମା ଲକ୍ଷ୍ମୀଙ୍କ ସମ୍ମୁଖରେ ଦୀପ ଜାଳି ଏହି ସ୍ତୋତ୍ରକୁ ପାଠ କଲେ ଅତ୍ୟନ୍ତ ଶୁଭ ଫଳ ପ୍ରାପ୍ତ ହୋଇଥାଏ। ତେଣୁ ଆସନ୍ତୁ ଶ୍ରବଣ କରିବା ସର୍ବଦେବକୃତ ଲକ୍ଷ୍ମୀ ସ୍ତୋତ୍ର। କ୍ଷମସ୍ୱ ଭଗବତ୍ୟମ୍ବ କ୍ଷମାଶୀଲେ ପରାତ୍ପରେ ଶୁଦ୍ଧ ସତ୍ତ୍ୱସ୍ୱରୂପେ ଚ କୋପାଦି ପରିବର୍ଜିତେ ଉପମେ ସର୍ବସାଧ୍ୱୀନାं ଦେବୀନାं ଦେବପୂଜିତେ त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं तत्कला सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दा वृन्दावने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे इत्युक्ता देवताः सर्वा मुनयो मानवस्तथा रुरुदुर्नम्रवदना शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्र लभते पुत्रं वैष्णवं चिरजीविनम्। परमेश्वर्ययुक्तं च विद्यावन्तं यशस्विनीं भ्रष्टराज्य लभेद्राज्यं भ्रष्टशील लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्ट धनं लभेत् कीर्तिहीन लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वद्धर्ममोक्षसुहृत्पदम्। इति सर्वदेवकृत लक्ष्मीस्तोत्रं सम्पूर्णम्। महालक्ष्मी नमो नमः। श्री लक्ष्मी अष्टोत्तर शतनाम स्तोत्रम्। देवी उवाच। देव देव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणभुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्याद्गुह्यतरं परम् दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकम्। तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासकरन्यास स इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदं भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैः नानाविधैः भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम्। अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम्। अनुग्रहप्रदां बुद्धिमनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मभवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नं प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनं चन्द्रं चन्द्रसहोदरीम्। चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्यम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहिं यशस्विनीं वसुन्धरामुदाराङ्गं हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां नृपवेश्मगतां नन्दां वरलक्ष्मीं वसुप्रदाम्। शुभां हिरण्यप्राकारां समुद्रतनया जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां। विष्णुपत्नीं प्रसन्नाक्षीं नारायण समाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मा विष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नं नमामि भुवनेश्वरीं। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गाधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्नन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमातः क्षीरोदजे कमल कोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये। त्रिकालं यो जपेत् विद्वान् षण्मासं विजितेन्द्रिय दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत प्रयत्नतः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः। भृगुवारे शतं धीमान् पठेत् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले। दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः। भुक्त्वा तु विपुलान् भोगान् अन्ते सायुज्यमाप्नुयात्। प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये। पठन्तु चिन्तये देवीं सर्वाभरणभूषिताम्। इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ସର୍ବଦେବକୃତ ଶ୍ରୀ ଲକ୍ଷ୍ମୀ ସ୍ତୋତ୍ର। क्षमस्व भगवत्यन्द क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं तत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दा वृन्दावने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगेहे गृहे लक्ष्मी गृहे गृहे। इत्युक्ता देवताः सर्वा मुनय मनवस्तथा रुरोदोर्नम्रवदना शुष्ककण्ठष्टतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतशुभम्। य पठे प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्या लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्र लभते पुत्रं वैष्णवं चिरजीविनम्। परमैश्वर्यं युक्तं च विद्यावन्तं यशस्विनीं भ्रष्टराज्य लभेद्राज्यं भ्रष्टर्षिर्लभेत श्रियम्। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टधनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वधर्ममोक्षसुहृत्पदम्। इति सर्वदेवकृत लक्ष्मीस्तोत्रं सम्पूर्णम्। श्री लक्ष्मी अष्टोत्तर शतनाम स्तोत्रम्। देवी उवाच। देव देव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तर शतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणभुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्याद्गुह्यतरं परम्। दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदम् पद्मादीनां वरान्तानां निधीनां नित्यदायकम् समस्तदेवसंसेव्यं अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकम्। तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता। क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासकरन्यास स इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदं भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैः नानाविधैः भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः। सरसिजनयने सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम्। अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम्। अनुग्रहप्रदां बुद्धिमनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयं करुणां लोकमातरम्। पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मभवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नं प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनं चन्द्रं चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं शुक्लमाल्यम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहिं यशस्विनीं वसुन्धरामुदाराङ्गं हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां नृपवेष्णगतां नन्दां वरलक्ष्मीं वसुप्रदाम्। शुभां हिरण्यप्राकारां समुद्रतनया जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मा विष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नं नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गाधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्नन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमातः क्षीरोदजे कमल कोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपेत् विद्वान् षण्मासं विजितेन्द्रिय दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत प्रयत्नतः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः। भृगुवारे शतं धीमान् पठेत् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले। दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः। भुक्त्वा तु विपुलान् भोगान् अन्ते सायुज्यमाप्नुयात्। प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये। पठन्तु चिन्तये देवीं सर्वाभरणभूषिताम्। इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। देवी उवाच। देव देव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणभुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्याद्गुह्यतरं परम्। दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदम्। पद्मादीनां वरान्तानां निधीनां नित्यदायकम्। समस्तदेवसंसेव्यं अणिमाद्यष्टसिद्धिदम्। किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकम्। तव प्रीत्यद्य वक्ष्यामि समाहितमनः शृणु। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता। क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासकरन्यास स इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदं भाग्यदां। हस्ताभ्यामभयप्रदां मणिगणैः नानाविधैः भूषिताम्। भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां। पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः। सरसिजनयने सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे। भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां। श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां। धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम्। अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं। नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम्। अनुग्रहप्रदां बुद्धिमनघां हरिवल्लभाम्। अशोकामृतां दीप्तां लोकशोकविनाशिनीं। नमामि धर्मनिलयां करुणां लोकमातरम्। पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीम्। पद्मभवां पद्ममुखीं पद्मनाभप्रियां रमां। पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं। पुण्यगन्धां सुप्रसन्नं प्रसादाभिमुखीं प्रभां। नमामि चन्द्रवदनं चन्द्रं चन्द्रसहोदरीम्। चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम्। आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीम्। विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं। प्रीतिपुष्करिणीं शान्तां शुक्लमाल्यम्बरां श्रियम्। भास्करीं बिल्वनिलयां वरारोहिं यशस्विनीं। वसुन्धरामुदाराङ्गं हरिणीं हेममालिनीं। धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां। नृपवेश्मगतां नन्दां वरलक्ष्मीं वसुप्रदाम्। शुभां हिरण्यप्राकारां समुद्रतनया जयां। नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम्। विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां। दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं। नवदुर्गां महाकालीं ब्रह्मा विष्णुशिवात्मिकां। त्रिकालज्ञानसम्पन्नं नमामि भुवनेश्वरीं। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गाधामेश्वरीं। दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम्। श्रीमन्नन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमातः। क्षीरोदजे कमल कोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये। त्रिकालं यो जपेत् विद्वान् षण्मासं विजितेन्द्रिय दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत प्रयत्नतः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः। भृगुवारे शतं धीमान् पठेत् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले। दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः। भुक्त्वा तु विपुलान् भोगान् अन्ते सायुज्यमाप्नुयात्। प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये। पठन्तु चिन्तये देवीं सर्वाभरणभूषिताम्। इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। महालक्ष्मी नमो नमः। विष्णुपत्नी नमो नमः। महालक्ष्मी नमो नमः। विष्णुपत्नी नमो नमः। चञ्चलाय नमो नमः। हरिप्रियाय नमो नमः। ସର୍ବଦେବକୃତ ଶ୍ରୀ ଲକ୍ଷ୍ମୀ ସ୍ତୋତ୍ରମ୍। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं तत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दा वृन्दावने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे। इति उक्ता देवता सर्वा मुनय मानवस्तथा रुरुदुर्नम्रवदना शुष्ककण्ठोष्ठतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम्। य पठे प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्य लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्र लभते पुत्रं वैष्णवं चिरजीविनम्। परमेश्वर्ययुक्तं च विद्यावन्तं यशस्विनीं भ्रष्टराज्य लभेद्राज्यं भ्रष्टशीलभेते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टधनं लभेत् कीर्तिहीन लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वधर्ममोक्षश्रोत्पदम्। इति सर्वदेवकृत लक्ष्मीस्तोत्रं सम्पूर्णम्। महालक्ष्मी नमो नमः। श्रीलक्ष्मी अष्टोत्तर शतनाम स्तोत्रम्। देवी उवाच। देव देव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तर शतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणभुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्याद्गुह्यतरं परम्। दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यं अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकम्। तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासकरन्यास स इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदं भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैः नानाविधैः भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम्। अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम्। अनुग्रहप्रदां बुद्धिमनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मभवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नं प्रसादाभिमुखीं प्रभां। नमामि चन्द्रवदनं चन्द्रं चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तं शुक्लमाल्यम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहिं यशस्विनीं वसुन्धरामुदाराङ्गं हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां नृपवेष्णगतां नन्दां वरलक्ष्मीं वसुप्रदाम्। शुभां हिरण्यप्राकारां समुद्रतनया जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मा विष्णु शिवात्मिकां त्रिकालज्ञानसम्पन्नं नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गाधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्नन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमातः क्षीरोदजे कमल कोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपेत् विद्वान् षण्मासं विजितेन्द्रिय दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत प्रयत्नतः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः। भृगुवारे शतं धीमान् पठेत् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले। दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः। भुक्त्वा तु विपुलान् भोगान् अन्ते सायुज्यमाप्नुयात्। प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये। पठन्तु चिन्तये देवीं सर्वाभरणभूषिताम्। इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। महालक्ष्मी नमो नमः। विष्णुपत्नी नमो नमः। महालक्ष्मी नमो नमः। विष्णुपत्नी नमो नमः।